स्थाप्यते तथा वाण्यात्मा स्थाप्यते तथा। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। सर्वेभ्यो नमांसि। महाकाव्यव्याख्यानमालायाः अद्यदिवसीयोपाख्याने भवतां समेषामपि स्वागतं। कुमारसम्भवस्य तृतीये सर्गे एतावत्पर्यन्तं सुधर्मायां कामदेवस्य प्रवेशः तथा च कामदेवेन इन्द्रम् उद्दिश्य रहसि यद् भाषितं तत्सर्वं व्याख्यातम् अवगतञ्च। सम्प्रति कामदेवं प्रति इन्द्रः प्रतिवक्ति एभिः श्लोकैः। अथोरुदेशादवतार्यपादम् आक्रान्तिसम्भावितपादपीठः सङ्कल्पितेऽर्थे विवृतात्मशक्तिम् आखण्डलः काममिदं बभाषे। आखण्डलः सहस्राक्षः, आखण्डलः सहस्राक्ष रुभुक्षास्तस्य तु प्रिया इति अमरकोशः। तस्मात् आखण्डलः इन्द्रः कामं कामदेवं मन्मथम् उद्दिश्य तं प्रति इदं बभाषे, इदं वक्ष्यमाणं वचनं बभाषे अवदत् अकथयत् इति अभिप्रायः। कीदृशः आखण्डलः, किं कृत्वा सः वक्तुमारभत इति चेत् आदौ कीदृशः आखण्डलः इति चेत् आखण्डलं विशिनष्टि अथवा आखण्डलस्य विशेषणमेवं कालिदासेन प्रदत्तम्। आक्रान्तिसम्भावितपादपीठः, आक्रान्त्य अर्थात् पादन्यासेन इति अभिप्रायः। स्वीयपादन्यासेन एव सम्भावितपादपीठः, पादस्य अथवा पादयोः यत् पीठं भवति तत् पादपीठम् अनुगृहीतमभवत्। केन इति चेत् आक्रान्त्या पादविन्यासेन, पादन्यासेन। इन्द्रस्य पादविन्यासेनैव, पादस्य अथवा पादयोः न्यसनादेव तस्य पादपीठस्य गौरवम् इतोप्यतिशयम्, इतोप्यधिकं सञ्जातम् इति अभिप्रायः। तस्मात् येन खलु पादपीठस्य गौरवं द्विगुणीकृतं तादृशः आखण्डलः, तादृशः इन्द्रः इति कवेः अभिप्रायः। आक्रान्तिसम्भावितपादपीठः, आक्रान्त्या सम्भावितं, सम्मानितं, द्विगुणीकृतं, गौरवितम् इति अभिप्रायः। गुरुतां नीतं पादपीठं येन सः आक्रान्तिसम्भावितपादपीठः आखण्डलः। कामस्य किं विशेषणम् इति चेत् सङ्कल्पितेऽर्थे, सङ्कल्पिते मन्त्रिभिः सह निर्णीते अर्थे, शम्भोश्चित्ताकर्षणरूपे अर्थे विवृतात्मशक्तिम् अर्थात् विवृता, प्रकाशिता, स्फुटीकृता, व्यक्तीकृता आत्मशक्तिः, आत्मनः या शक्तिः, सामर्थ्यं, बलं, येन सः विवृतात्मशक्तिः। विवृतात्मशक्तिः कः? कामदेवः। पूर्वमपि तेन बहूनां चेतांसि आकृष्टानि खलु, तस्मात् विवृतात्मशक्तिः कामः। अत एव कथ्यते सङ्कल्पितेऽर्थे यो अर्थः देवताभिः सम्मन्त्र्य निर्णीतः तस्य अर्थस्य सम्पादने, तस्य अर्थस्य सिद्धौ विवृतात्मशक्तिः। आत्मनः आकर्षणरूपशक्तिर्या विद्यते तां शक्तिम् आबहोः कालात् मन्मथः प्रकाशितवान्। अथ एव सः विवृतात्मशक्तिः इति कथ्यते। तादृशं विवृतात्मशक्तिं कामदेवं मन्मथम् आबभाषे, बभाषे अकथयत्। कथं,
किं कुर्वन् एवं वक्तुम् उपक्रमत इन्द्रः इति चेत् अथ तदनन्तरं कस्यानन्तरम् इति चेत् मन्मथस्य वचनश्रवणानन्तरं मन्मथेन कथितं खलु कुर्यां हरस्यापि पिनाकपाणेर्धैर्यच्युतिम् इति मन्मथेन कथितम् एतच्छ्रवणानन्तरम् एतद्वाक्यश्रवणानन्तरम् अथ तदनन्तरम् ऊरुदेशाद् अवतार्य पादम् ऊरुदेशाद् अवतार्य स्वीयं पादं चरणम् ऊरुदेशाद् ऊरुप्रदेशात् अनेनैव ज्ञायते इन्द्रः सुधर्मासभायां सिंहासने कथमासीनः अभूत् इति चिन्तयितुम् ऊहितुं शक्नुमः। भद्रासने वा सुखासने वा आसीनः देवेन्द्रः यदा खलु मन्मथः एवमकथयत् तदा मन्मथं प्रतिवक्तुं स्वीयं चरणं पादपीठे विन्यस्तवान् इति अभिप्रायः। तदेव कथयति कालिदासः ऊरुदेशात् पादम् अवतार्य अधो निक्षिप्य आक्रान्तिसम्भावितपादपीठः स्वीयचरणस्य विन्यासेनैव पादपीठस्य गौरवमपि द्विगुणीकृतः आखण्डलः इन्द्रः संकल्पितेऽर्थे देवताभिः निर्णीते शम्भोश्चित्ताकर्षणरूपाख्ये अर्थे विषये विवृतात्मशक्तिम् आत्मनः आकर्षणरूपशक्तिं प्रकाशितवन्तं कामं मन्मथम् इदम् अग्रे वक्ष्यमाणं वचनं बभाषे अकथयत् इति। किम् अकथयत् इति तु अग्रिमे श्लोके कालिदासः कथयति सर्वं सखे त्वय्युपपन्नमेतत् उभे ममास्त्रे कुलिशं भवांश्च पूर्वं तपोवीर्यमहत्सु कुण्ठं त्वं सर्वतोगामि च साधकं च इति। हे सखे हे मित्र इति। कार्यं सम्प्रति मन्मथेनैव साधनीयम्। अत एव इतोऽप्यतिशयेन प्रीत्यादरेण इन्द्रः कथयति हे सखे हे मित्र त्वयि सर्वम् एतत् उपपन्नं यत्त्वया कथितं यत्त्वया प्रतिपादितं यद्यत्त्वया उक्तं तत्सर्वमपि त्वयि उपपन्नं त्वयि सिद्धमेव नास्ति तत्र संशयः। अत एव कथयति इन्द्रः यत् मम द्वे उभे अस्त्रे अस्त्रद्वयं मम भवतः के ते इति चेत् कुलिशं भवांश्च कुलिशं वज्रायुधं भवान् कामः अर्थात् इन्द्रस्य द्वे अस्त्रे इन्द्रस्य अस्त्रद्वयं वज्रायुधमेकं कामः अन्यः। किमर्थम् अस्त्रद्वयम् आवश्यकम् इन्द्रस्य कृते इति चेत् स्वयम् इन्द्र एव कथयति पूर्वं तपोवीर्यमहत्सु कुण्ठं पूर्वम् अर्थात् कुलिशं भिदुरं वज्रं तत्तु तदायुधं तु तपोवीर्यमहत्सु तपोवीर्यम् अर्थात् तपसा साधितम् आविष्कृतं यत् वीर्यं शक्तिः तपोवीर्यं तपश्शक्तिः तपश्शक्त्या एव येषां महत्त्वं भवति ते तपोवीर्यमहान्तः तेषु तपोवीर्यमहत्सु अर्थात् तपस्विषु साधकेषु इत्यर्थः। साधकेषु विशिष्य कुण्ठं किं कुण्ठं पूर्वं कुण्ठं पूर्वं मम प्रधानम् आदिमम् अस्त्रं यद्विद्यते वज्रायुधं तत्तु कुण्ठं व्यर्थं मोघम् इत्यर्थः। कुण्ठो मन्दः क्रियासु च इति अमरसिंहेन उक्तम् अमरकारेण उक्तम् अर्थात् मन्दो भवति तेषां कृते वज्रायुधस्य प्रयोगादपि न किञ्चित् लभ्यते अतः तेषु वज्रायुधस्य प्रयोगः अकिञ्चित्करः। अत एव भवान् मम द्वितीयमस्त्रं भवतः वैशिष्ट्यं किम् इति चेत् कथयति इन्द्रः त्वन्तु अत्र प्रथमस्य चकारस्य तु इति अर्थः। त्वन्तु सर्वतोगामि सर्वत्र गन्तुं शक्यः भवान् तपस्विष्वपि गन्तुं शक्यः दैत्येष्वपि गन्तुं शक्नोति भवान् सर्वत्रापि
सर्वेषु जन्तुषु सर्वासु अवस्थासु सर्वदापि कामस्य प्रचुरता कामस्य प्रभावः भवत्येव सृष्टिनियमोऽयम्। अत एव इन्द्रः कथयति यत् त्वं सर्वतोगामी सर्वत्र गन्तुं भवान् शक्नोति अपि च साधकञ्च। साधकम् अर्थात् मदीयं कार्यं भवान् सर्वदा साधयति च, न केवलं सर्वत्र भवान् गच्छति अपि तु कार्यं साधयत्यपि। अत एव त्वं सर्वतोगामी च साधकञ्च त्वम् असि इति अभिप्रायः। त्वं सर्वतोगामी असि, त्वं साधकम् असि। अवश्यमेव कार्यसिद्धिं करिष्यसि भवान्, करिष्यसि त्वम् इति इन्द्रस्य अभिप्रायः। अग्रे पुनः कथयति अवैमिते सारम् अतः खलु त्वां कार्ये गुरुणि आत्मसमं योक्ष्ये व्यादिश्यते भूधरतामवेक्ष्य कृष्णेन देहोद्वहनाय शेषः। हे मन्मथा, अहं ते सारं ते बलं, सारम् अर्थात् बलं, ते पराक्रमम् अवैमि जानामि, सम्यक्तया जानामि अहं भवतो बलं, भवतः पराक्रमम् अहमवैमि, अहं जानामि। अतः एव त्वां गुरुणि कार्ये महत्वपूर्णे कार्ये इति अर्थः। गुरुभूते कार्ये त्वाम् आत्मसमम् आत्मनः समः त्वं मम समानं त्वां नियोक्ष्ये नियोजयामि। अतः एव नियोजयामि खलु यतः अहं भवतः बलं जानामि, अतः एव कारणात् भवन्तम् अहम् आत्मसमं मन्ये, भवान् मम समानः। अत एव गुरुणि कार्ये गुरुभूते कार्ये प्रकृष्टतमे कार्ये नियोक्ष्ये नियोजयामि। अत्र प्रतिवस्तूपमाम् उपपादयति। बिम्बप्रतिबिम्बभावतया अत्र विषयं प्रस्तौति कालिदासः। भूधरतामवेक्ष्य कृष्णेन, केन? कृष्णेन, महाविष्णुना इति अभिप्रायः। महाविष्णुना देहोद्वहनाय, स्वीयस्य देहस्य शरीरस्य उद्वहनाय धारणाय शेषः व्यादिश्यते, आदिशेषः आदिश्यते। अर्थात् कृष्णः आदिशेषम् आदिशति। किमर्थं? देहोद्वहनाय, महाविष्णोः शरीरधारणाय आदिशेषः आज्ञाप्यते। केन? महाविष्णुना, कृष्णेन। किमर्थं? भूधरतामवेक्ष्य, यस्माद्धेतोः आदिशेषः सम्पूर्णम् इदं विश्वं वोढुं समर्थः, भुवं धर्तुं क्षमः भूधरः। अत एव तस्मिन् भूधरता विद्यते। तस्मिन् विद्यमानां भूधरताम् अवेक्ष्य सम्पश्य परामृश्य भगवान् महाविष्णुः आदिशेषम् आदिशति। किमर्थमादिशति? किं कार्याय आदिशति? देहोद्वहनाय। अत एव भगवान् महाविष्णुः तस्मिन् शेते, आदिशेषे शेते। किमर्थमिति चेत् आदिशेषः यदा सम्पूर्णमपि इदं विश्वं धर्तुं समर्थः तर्हि मामपि अयं धर्तुं समर्थः इति भगवतोऽभिमतं। यथा तथा भवतः पराक्रमं बलम् अहं जानामि। अत एव गुरुणि कार्ये, अतिमहत्त्वपूर्णे देवकार्ये भवन्तमहं नियोजयिष्यामि इति कामदेवं प्रति इन्द्रः अकथयत्। अग्रेपि इन्द्रस्य वचनानि सन्ति, तानि तु श्वः पश्यामः इति एतावदेव उक्त्वा विरमामि। धन्यवादाः।